यात इष शिवतमा शिवं बभूव ते तनुः शिवा शरव्या यातपतया नो रुद्रमृडया याते रुद्रशिवा तनूरघोरा पावकाशिनी तया नस्तनुपाशन्तमया गिरिशन्ताभिचाकशीः यामिषं गिरिशन्तहस्ते विवर्षस्तवे शिवाङ्गिरित्रताङ्गरुमाहि गुंसेत् पुरुषं जगत् शिवेन वचसा त्वा गिरिशाच्छापदामसि यथा नः सर्वमिद्यगतयक्ष्मकं सुमना असद अध्यवोचदति वक्ता प्रथमो दैव्योऽभिषद बहिर्गुश्च सर्वाञ्जम्बजन् सर्वाश्च यातु धान्यः असव्यस्ताम्रो अरुणमुदबभ्रुस्व मङ्गलः ये चेवागुं रुद्रा अपितो दिक्षुश्रिताः सहस्रशो वैशागुं मेढयीमहे असव्यो वसर्पति नीलग्रीवो विलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहार्यः उदैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो गरन्नमः।